तुरात्मा चत्रव्यू हस्तरोतम रस्तरोपुत्र भोक्ता सहिष्णोरतगदारी तहा अनखोविदयोदेता विश्वयोन बुनरवसु हु उपेन्द्रोवा मना प्राम्शुरामोग्हशुचिरुर्दितहा अतीन्द्रिय संग्रह सरगोद्धतात्म नियमो यमः योगी वीरः माधव गोमतु अतीन्द्रियो महामयो महोत्सव महाबलः महाबुद्धर महावीर्यो महाशक्तर महात्युतिः अनिर्देष्टवपु श्रीमाननीयात्मा महाकृ महेष्वा भरता श्रीनिवासतिः अनिरुद्धः सदानन्दो गोविन्दो कृष्पतिः मयितिरुदमनो हिण्यनाभ सुत पद्मनाभ प्रजापति अमृतुसरवृक् सिंह सन्धाता सन्धिमा स्थि अजो दर्मर्षण शास्ता विश्वतात्मा सुरारिह गुरुर्गुरुतमो धाम सत्य निमिषो निमिष अग्रणी ग्रामणि श्रीमान्या योनेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षःसहस्रपात् आवरतनो निवृत्तात्मा सम्प्रतः सम्भ्रमरधनः अहं संभरत को वर्णिरोध नर निरोधरणी नरः सुप्रसादा प्रसन्न आत्मा विश्व भुक्ति गुरु सत्कारता संस्कृतस नर नारायणो नरः असिंखेयो प्रदीय आत्मा विशिष्ट शिष्य कृच्छति हि सिद्धार्त सिद्ध सिद्धि ऋषायि ऋषभो विष्णुर् ऋष परवा ऋषोदरा वरघनो वर्तमानस्त विविक्त श्रुति सागरः सुबुधो ध्रुवद्रोग्गनि महीन्द्रो वसुतो वसुभूः नयकरूपो प्रहद्रूपः श्रीविष्ट प्रकाशनाः ओलरस्यो प्रकाशात्मा प्रतापनाः रुद्धस पर्ष्टाक्षरो मंत्रस दंडाम शरोर्भास करत्युद्धी अमृताम्शुद्भवो भानुशशविंदो सूरेश वराह ओषधं दगतसे तु सत्यधरमा पराक्रमाहं भूतरभव्यभवनाधापावनापावनो

निधिरतिष्ठानम प्रमत्तः प्रतिष्ठितः स्कन्धस्कन्धधरोधुर्य वरदो वायुवाहनः वासुदेवोर्थानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारश्रूरशूररुदनेश्वरः अनुकूलश पद्मी पद्मीपद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगरभः शरीरकृत् महद्विरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविरहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः महीधरो महाभागो वेगवानमिताशन उद्भवक्षोभणो देवश्रीगरव परमेश्वर करण कारण करता विकरता गहनो गुहा व्यवसायो व्यवस्थान संस्थान स्थान दो ध्रुव परमस्पष्टस्तुष्टस्पुष्टसुभिक्षणः रामो विरामो विरधो मार्गो श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणतः प्रणवः पृथुः हिरण्यकरभश्यत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनकालः परिग्रहः उग्र संवत्सर ओ दक्षो विश्रामो विश्व दक्षिण विस्तारस्तावरस्ताणु प्रमाण बीजम अर्थो नर्थो महाकोशो महाभोगो महाधन अनरविन्नस्तविष्ठो भूधर्मयूपो महामथ नक्षत्रनेमिर नक्षत्रे क्षमक्षामः समीहनः यज्ञ इत्यो महेजश्च क्रतुः सत्रं सतां गतिः विमुक्तात्मा सर्वज्ञोत्त सुघोषस्तु खदसहृत मनोहरोचितक्रोधो वीरबाहुरविदरणः वी स्वापनस्वपशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सरो वत्सी रत्नगरबोधनेश्वरः कृद्धर्म कृद्धरमी सदसक्षरमक्षरम् अभिज्ञाता सहस्रां शुरविधातालक्षणः प्रभस्तिनेमिः सत्तस्तत्सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतृगोक्ता ज्ञानगम्यः पुरातनः शरीरीभूतदृग् कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुसत्तमः पुरु विनयोदयः सत्यसन्धोदाशाह सदा जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अंभो निधिरनंतात्मा महोदधिशयोन्तक अदो महारहस्वभाव्योदिता मित्र प्रमोदन आनंदो नंदो नंद सत्यधर्मात्रिविक्रम महर्ष कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपद त्रिदशाध्यक्षो महाबलाओं को विद्युतश्रेणा कनकंगडी गुप्त्योग भीरोगानों गुप्तस्तक रगदा धरह ये था स्वांगों दित्रकर्षनों दृढ़ संकर्षनों चुता हरुनोवरुनो रक्षा पुष्कराक्षो महामना भगवान भगवान दीवनमाली हरायुथा आदित्यो ज्योतिरादित्य सहिष्णुरुगतिसत्तमः सुधन्वाः खण्डपरशुरदारुणो द्रविणः क्रदः दिवसृक्तिव्यासो वाचस्पतिरयोनिदः त्रिसामासामग्रस्सा मेषजम्भिषक् संन्यासकृच्छमः शान्तो निष्ठा शाक्तेः परायणम् शुभाङ्गः कुमुदः कुबलेशयः गोहितो गोपतरगोप्ता वृषभाक्षो वृषप्रियः अनिवरति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्स वत्स श्रीवास श्रीपति श्रीमताम्बरः श्रीध श्रीश्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयश्रीमाल्लोकत्रयाश्रयः स्वप्स्वङ्गशतानन्दो नन्दरजोतरगणेश्वरः विजितात्मा विधेयत्मा सत्कर्ति संशय उदीर्णसुरनीशातस्थि भूषयो भूषणों भूतोक शोकनाशन अर्चिष्मिता विशुद्धात्मा विशोधनः अनिरुद्धोः प्रतिरतः प्रद्युम्नोमितविक्रमः कालनेमिनिः वीरश्रोष्योरिजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवं कामपालं कामीकान्तकृतागमः पुरविष्णुरवीरोदन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मग्रद ब्रह्मा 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 विवर्धना ब्रह्मा विप्राह्मणो ब्रह्मे ब्रह्मग्नो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकतुर महायज्वा महायज्ञो महाहविः सव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारण प्रियः पूर्णा पूरा पुण्य पुण्य तीर्थराम मया वसुरेता मनु जबस तीर्थ करोबसुरेता वसुप्रदा हर वसुप्रदोवा सुरे ओबसुरो वसुमाना हरि ही सद्गत सत्ता सत्पुत सत्परायना हाँ तूरसेनो यजुष्ठसन्निवा ससुया भूता वासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो पराजितः विश्वमूर्तरमहामूर्तरीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरौ व्यतः शतमूर्तिशतानः एको नैकमनुत्तमम् लोका बंधुरो लोकनाथो मधो भक्तावत सलहा सुवर्णावर्णो हेमांगो वरांगस चंदरांगदी वीरहावशम श्रुत्यो खृताशीर अमानी मानदो मान्यो लोकस्वामी त्रिलोकत्रिक सुमेधा मेधा दोधन्य सत्यमेधा धरा धरा तेजोवर्षो द्युतिधारस सर्वशस्त्राभ्रदांबरहां प्रद्रहो निक्रहो वेक्रो निकशंगो गदाग्रजहां चत्रमूर्तिस चतुरात्मा चत्रभाव चत्रवेद अभिदेकपद समावर्तो निवृत्तात्मा तुरजयो दुर्लभो दुर्गमो दुर्गो दुराभासो दुरा शुभाङ्गो लोकसारङ्गतं तु स्कं तु वर्धनः इन्द्रकर्म कृतागमः सुन्दर सुन्दो रत्ननामस्तु लोचनः वा न सुवर्ण बिंदु रक्षोभ्य सर्ववाकीश्वरेश्वर महाह्रदो महागर्दो महाभूतो महानिधि कुमुद कुंदर कुंद परजन्य पावनो नील अमृतांशोमृत वपुसर्वज्ञ सर्वतो मुख सुलभ सुव्रत सिद्ध शत्रु नेग्रोदो सहस्राक्ष वर्षत् जानोरां रिशुदनहां सहस्रां शब्दज्वसत्तयी धासतावाहनहां अमूर्धिरानखोजिंतो भयकर थयनाशनहां धृतस्वधृतस्वास्य प्राग्वंशोभंशवर्धनः भारभृक्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणक्षामः वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयिता यमः अपराजितः सर्वसहो नियन्ता नियमो यमः

भुतः सनासनातनतमःलः कपिलो यस्ति दस्वस्ति कृस्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः अरोद्रः कुण्डली चक्रीविक्रम्योति दशासनः शब्दादिकष्टब्दसः शर्वरीकरः क्रूरः पेशरो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयपुण्यश्रवणकीर्तनः उक्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो दीपनः पर्यवस्थितः चतुरस्रोगभीरात्मा विदिशो विरदिशो दिशः अनादर भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गलः जननोदन जन्मादर भीमो भीमपराक्रमः आधारणि पुष्पः सप्रजागरः ऊर्ध्व सत्पदातारः प्राणदः णं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्ममृत्युदराधिगः फूर्भुवस्वस्तरुस्तारसविता प्रपितामहः यज्ञो यज्ञपत यद्वा यज्ञाङ्गो यज्ञवाहनः यज्ञप्रत्यज्ञकृत्यज्ञभुक्त्यज्ञसाधनः यज्ञान्तकृत्यज्ञ आत्मयो निःस्वयं जातो वै खानः समगायनः देवकीनन्दनस्रष्टाशतीशः पापनाशनः शङ्खभृन्नन्दकीचक्रीशाङ्गथं वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ न मयि वनमाले गदीशाङ्गे शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाले गदीशाङ्गे शङ्कीचक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु

अनंताय नम गोविंदय नमः अच्युताय नम अनताय नम गोविंद नम अर्च्युताय नम अनताय नम गोविंदय नमः अच्युताय नमः अनताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय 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 नमः गोविन्दाय नमः अच्युताय नमः अनंता नम गोविंदय नम अच्युताय नम अनताय नम गोविंदय नम अच्युताय नम अनताय नम गोविंदय नम

Ananta yana maham, Govinda yana maham, Acuta yana Ananta yana maham, Govinda yana maham, Acuta yana Ananta दुर्वारदेवारिनिकायपालं संसारसिन्धोरपरञ्जकूलं कृष्णाप्रदत्ताक्षय सिन्धुकूलं भवार्णवस्योत्तरणानुकूलं तमालनीलं धृतहेमलं विश्वस्य मूलं द्विविधोरुलीलं भैष्णीविरोलं भुवनेकपालं भक्तालवालं प्रणमा

पञ्चमे स्वीयपरयाय कृष्णसेवामहोत्सवे विश्वेशतीर्थयतिना रचितं पद्यपञ्चकम् तपस्वाध्याय शुश्रूषा कृष्णपूजारथं विश्वेशमिष्टदं वन्दे परुलाचक्रवर्तिनं श्रीकृष्णार्पणमस्ते